हरिः ओम श्री गुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 29 श्लोका 2. श्यामां श्यामां रुचा अपि वयसा अपि रुचा अपि वयसा अपि तनुं तदानीं श्यामां रुचापि वयसापि तनुं तदानीं श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तः असि प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं. पीयूषकुम्भकलहं परिमुच्य सर्वे पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णा आकुलाः प्रतिययुः त्वत् त्वदुरोजकुम्भे प्रतिययुस्त्वदुरोजकुम्भे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे